ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। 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 ॐ कालेश्वराय विद्महे कालांतकाय धीमहि
तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्।
ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालान्तकाय धीमहि
तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्। ॐ कालेश्वराय विद्महे कालांतकाय धीमहि तन्नः शिवः प्रचोदयात्।